पशूनां पतिं पापनाशं परेशं गजेन्द्रस्य कृतिं वसानां वरेण्यं जटाजूटमध्ये पुरत्काङ्गवारिं महादेवमेकं मरामि स्मरारिं महेशं सुरेशं सुरारातिनाशं विभुं विश्वनाथं विभूत्यङ्गभूषम् विरूपाक्षमिन्द्रकमग्न्युं त्रिनेत्रं तदानन्दमीडे प्रभुं पञ्चवक्त्रम् गिरीशं गणेशं गले नीलवर्णं गवेन्द्रादिरूढं गुणातीतरूपं भवं भास्वरं भस्मनाभूषिताङ्गं भवानीकलत्रं भजे पञ्चवक्त्रम् शिवाकान्तशम्भो शशाङ्कार्धमौले महेशानशूलिं जटाजूतधारिं त्वमेको जगद्व्यापको विश्वरूपा प्रसीद प्रसीद प्रभो पूर्णरूपा परात्मानमेकं जगद्बीजमाद्यं निरीहं निराकारमोङ्कारवेद्यं यतो जायते बाल्यते येन विश्वं तमीशं भजे लीयते यत्र विश्वं न भूमिर्न चापो न बहिर्न वायुर्न चाकाशमान्तेन तन्त्रान नीत्रा न क्रोषा न शीतं न द्वेषेण वेषो न यस्वास्तिमूर्तिस्त्रिमूर्तिं तमीडे यस्कास्तिमूर्तिस्त्रिमूर्तिं तमीडे अयं शाश्वतं कारणं कारणानां शिवं केवलं भासकं भासकानां तुरीयं तमः पारमाद्यन्तहीनम्।